अगस्त्यकृतलक्ष्मीस्तोत्रम् महालक्ष्मी नमस्तुभ्यं नमस्तुभ्यं सुरेश्वरे हरिप्रिये नमस्तुभ्यं नमस्तुभ्यं दयानिधे पद्मालये नमस्तुभ्यं नमस्तुभ्यं शिवप्रिये सर्वभूतहितार्थाय वसुवृष्टिं सदा कुरु जगन्मातर्नमस्तुभ्यं नमस्तुभ्यं कृपावती दयावती नमस्तुभ्यं विश्वेश्वरीं नमो नमः नमः क्षीराब्धितनये नमस्त्रैलोक्यधारिणी शशिवक्त्रे नमस्तुभ्यं रक्ष मां शरणागतम् रक्षत्वं देवि देवेसि देवदेवे वल्लभे दारिद्र्यान्तात्राहि मां लक्ष्मी कृपां कुरु ममोपरि नमस्त्रैलोक्यजननी नमस्त्रैलोक्यपावनी ब्रह्मादयो नमान्वित्वं जगदानन्ददायिनी विष्णुप्रिये नमस्तुभ्यं नमस्तुभ्यं जगद्धिते आर्तिहन्त्री नमस्तुभ्यं समृद्धिं कुरु मे रमे पद्मवासे नमस्तुभ्यं चपलायै नमो नमः चञ्चलायै नमस्तुभ्यं ललिताय नमो नमः नमः नमाह प्रद्युम्नमातस्ते पाहि मां त्वां नमाम्यहं परिपालय मां मातः सर्वदा शरणागतम् शरणं त्वां प्रपन्नोऽस्मि कमले कमलालने त्राहि त्राहि महालक्ष्मी परित्राणपरायणे भूषयते रूपं लक्ष्मीभूषयते कुलं लक्ष्मी भूषयते विद्याम् सर्वां लक्ष्मी विशिष्यते त्वमेव जननी लक्ष्मी पिता लक्ष्मी त्वमेव च भ्राता त्वं च लक्ष्मी, विद्या लक्ष्मी त्वमेव च त्राहि त्राहि महालक्ष्मी त्राहि त्राहि सुरेश्वरी त्राहि त्राहि जगन्मातः दारिद्र्यान्तात्रा हि वेगतः नमस्तुभ्यं जगद्दात्री विद्याद्यैत्रे नमो नमः धर्मध्वजे नमस्तुभ्यं नमः सम्पत्तिदायिनी दारिद्र्यार्णवमग्नोऽहम् निमग्नोऽहं रसातले मज्जमानं करं धृत्वा अभ्युद्धरत्वं रमे धृतं किं लक्ष्मी बहुनोक्तेन जल्पितं च पुनः पुनः अनन्ये शरणं नास्ति सत्यं सत्यं हरिप्रिये